ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे। गुरुब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्री गुरुवे नमः। नमस्सभाय साध्यक्षाय। तत्र सर्वादौ गुरुचरणान् प्रतिपत्य सभायाम् उपस्थितान् विदिशश्च नत्वा प्रदत्तः विषयः वर्तते यथाभाष्यं हेत्वाभासनिरूपणं। तं विषयम् अधिकृत्य यथामति यथा अवगति किञ्चित् अत्र वक्तुमिच्छामि। तत्र प्रमाणप्रमेयसंशयप्रयोजन इति सूत्रात् प्रमाणप्रमेयसंशयप्रयोजन इति सूत्रेण तावत् तत्र षोडशपदार्थानां तत्त्वज्ञानात् निःश्रेयसाधिगमः इति षोडशपदार्थानां तत्त्वज्ञानात् निःश्रेयसः नाम मोक्षप्राप्तिः भवति इत्यादिकं प्रतिज्ञाय तदनु मोक्षः कथं प्राप्यते इति द्वितीयसूत्राद् उक्त्वा क्रमशः पदार्थानां निरूपणं कृतं। तस्मिन्नेव क्रमे चतुर्दशपदार्थः भवति हेत्वाभासाख्यः। तत्र साक्षात् सव्यभिचारविरुद्ध कालातीताः हेत्वाभासाः इति त्रयोदश एवं चतुर्दश एवं चातिनिग्रहस्थानम् एवं तत्र साक्षात् विभागपरतया एव तत्र सूत्रम् उपदिष्टं वर्तते। तत्र भाष्यकारः किञ्चित् सूत्रस्य अवतरणविषये किञ्चित् वदति। तत्र पञ्चावयवनिरूपणप्रसङ्गे हेतोः लक्षणं किम् इति चेत् तत्र हेतोः केचन धर्माः तत्र उपदिष्टाः वर्तन्ते। एतादृशधर्मसहितः यः भवति सः सद्धेतुः इति तत्र उक्तमस्ति। तस्मात् शिष्याणां झटिति जिज्ञासा जायेत। तर्हि एतादृशधर्मसहितः यदि सद्धेतुः तर्हि असद्धेतुः कीदृशः इति जिज्ञासा स्यात्। तादृशजिज्ञासा पूरणाय इदं सूत्रं प्रणीतम् इत्युक्तम्। अत एव हेतुलक्षणाभावात् अहेतवः हेत्वद् आभासमानाः हेतवः अहेतवः हेत्वाभासाः इत्युक्तं। तत्र हेतुलक्षणं किम् इति चेत् तत्र पक्षसत्व सपक्षसत्व विपक्ष असत्व अबाधितत्व असत्प्रतिपक्षतत्वम् इति एतादृश पञ्चरूपोपन्नत्वं हेतोः लक्षणं वक्तुं शक्यते। एवम् अत एव तत्र मणिकारस्य एतादृशं लक्षणकरणमपि इतः एव आगतम् इति ज्ञातुं शक्यते। तर्हि यः दुष्टहेतुः वर्तते तस्मिन् इमे धर्माः न वर्तन्ते, परन्तु हेतुसामान्यादिति तत्र पदं प्रयुक्तं। सामान्यपदम् अत्र सादृश्यपरं। कथं सादृश्यमस्ति इति चेत् तत्र वार्तिककारः तत्र भाष्ये तु किमपि नोक्तं। वार्तिके तावत् एतेषां हेतूनां सद्धेतुभिः सह कथं सामान्यम् इति प्रश्नं कृत्वा वार्तिककारः प्रतिज्ञानन्तरं प्रयोगः एव तत्र सामान्यम् इत्युक्तं। यथा न्यायप्रयोगस्थले पर्वतो वह्निमान् इति प्रतिज्ञानन्तरं हेतोः तत्र प्रयोगः क्रियते, तद्वत् असद्धेतूनामपि प्रयोगः भवितुमर्हति इति कृत्वा इदमेकं सामान्यम् इत्युक्तम्। अनन्तरं प्रसन्नपदटीकायां तावत् सामान्यं कीदृशम् इत्युक्तौ पञ्चमी पञ्चम्यन्तत्वं वा एवं तत्र पञ्चमी विभक्तिप्रतिपाद्य पञ्चम्यन्तपदत्वप्रतिपादकत्वमेव सामान्यम् इत्युक्तं। प्रतिपाद्यत्वं यथा पर्वतो वह्निमान् धूमात् इत्यत्र पञ्चम्यन्त हेतुत्वबोधकविभक्त्यन्तप्रतिपाद्यत्वम् इति एवमेवं वार्तिके यदुक्तं तदेव नवीनग्रन्थः मास्तु। अनन्तरं वार्तिके इतोपि उक्तं। तत्र हेतोः केचन धर्माः पूर्वं निर्दिष्टाः, तेषु एकः वा अथवा द्वयं वा धर्मः अत्रापि दुष्टहेतुः भवति चेत् तदपि असद्धेतोः सद्धेतुना सह सादृश्यं सामान्यम् अस्माभिः स्वीकर्तुं शक्यते इत्युक्तम्।
अनन्तरं झटिति वार्तिककारेण कति हेत्वाभासाः वर्तन्ते अस्य सूत्रस्य प्रणयने उद्देश्यं किम् इत्युक्तौ विभागपरतया एव इदं सूत्रं तत्र प्रणीतं विभागकरणमेव उद्देश्यम् इत्युक्तं तर्हि आदौ सामान्यज्ञानं ततः विशेषजिज्ञासा ततः विभागः इति कश्चित् क्रमः वर्तते तर्हि सामान्यलक्षणम् अनुक्त्वा साक्षात् कथं विभागः प्रणीतः सूत्रकारेण इति चेत् तत्र हेतुवद् आभासन्ते इति हेत्वाभास इति व्युत्पत्त्या तत्र हेतुवत् इत्यत्र हेतोः ये धर्माः वर्तन्ते नाम पञ्चरूपोपन्नत्वम् इति यः धर्मः वर्तते वत् तदुत्तरवर्ति वत् प्रत्ययस्य तद्भिन्नत्वे सति तद्रूपेण भासमानत्वम् इति अर्थं स्वीकृत्य पञ्चरूप अभावत्वे सति तद्रूपेण भासमानत्वम् इत्यर्थे विशेषणांश एव तत्र लक्षणम् अतः इदं तु तत्र स्वरसतः व्युत्पत्त्या एव ज्ञायते इति कृत्वा तत्र विभागकरणे क्लेशः नास्ति इति तत्र उक्तमस्ति तर्हि एतावता अनन्तरं वार्तिककारेण कति हेत्वाभासाः तत्र वर्तन्ते इति प्रश्ने सः षड् सप्तत्यधिक एकशतं तत्र हेत्वाभासाः वर्तन्ते इति गणनां टीकायां किल वार्तिके एव अस्ति साक्षात् टीके तु एकोन 176 इत्येव अस्ति तत्र क्रमशः नाम सर्वं न निरूप्यते अतः कालः न भवति परन्तु सः सङ्ग्रहं कृत्वा तत्र प्रदर्शितवान् कथम् एतावन्तः हेत्वाभासाः इत्युक्तौ वस्तुभेदेन पुरुषभेदेन तत्र हेत्वाभासानामपि तत्र भेदः भवति अत्र साध्यव्यापकधर्माः षोडश वर्तन्ते साध्य एकदेशवृत्तिधर्मभेदाः षोडश रूपा वर्तन्ते अनन्तरं साध्य आवृत्तिधर्माः षोडश वर्तन्ते इति षोडशत्रिकम् अनन्तरं विशेषणविशेष असिद्धिभेदाः चतुष्षष्टि वर्तन्ते एवं समर्थ असमर्थ विशेषणविशेष असिद्धिभेदाः अपि चतुष्षष्टि वर्तन्ते इति कृत्वा आहत्य चतुष्षष्टिद्वयम् अनन्तरं षोडशत्रिकम् आहत्य षड् सप्तत्यधिकशतं तत्र भेदाः अस्माभिः वक्तुं शक्यते तर्हि ते सर्वेपि कुतः न निरूपिताः इत्युक्तौ एतेषां सर्वेषामपि सारभूततया तत्र पञ्चहेत्वाभासाः तत्र उट्टङ्किताः वर्तन्ते इति वार्तिककारस्य आशयः अतः अयं इदं यत् सूत्रं वर्तते विभागपरतया एव सूत्रं प्रणीतम् इति वैशेषिकैः त्रयः एव तर्हि प्रथमम् अस्ति तत्र सव्यभिचारः अनेकान्तिकः सव्यभिचारः इति सूत्रं किं त्यक्तं तत्र तैः विरुद्धासिद्धसन्दिग्धम् अलिङ्गं विरुद्धासिद्धसन्दिग्धम् अलिङ्गं काश्यपो ब्रवीति इति वाक्यमस्ति सन्दिग्धश्च अनपदेशः इति सूत्रम् असन् सन्दिग्धश्च अनपदेशः विरुद्धः असन् संदिग्धश्च अनपदेशः इति वैशेषिकसूत्रं विरुद्धः अस्ति संदिग्धः अस्ति संदिग्धः न व्यभिचारी अनैकान्तिकः असन् इत्यस्ति असिद्धः विरुद्धः अस्ति अनन्तरं प्रतिपक्षः बाधितः एतद्वयमपि तत्र अन्यत्र अन्तर्भाव्यते वस्तुतः सत्प्रतिपक्षस्य अन्तर्भावे क्लेशः नास्ति बाधितस्यापि बाधने सत्प्रतिपक्षबाधितयोः सत्प्रतिपक्षस्य बाधस्य च व्याप्यव्यापकभावः वर्तते अतः एकेन अलं बाधस्तावत् असङ्कीर्णस्तु दुर्लभः असङ्कीर्णः दुर्लभः यत् सर्वम् उपस्कारे अस्ति शङ्करमिश्र उपस्कारे अस्ति परन्तु शतकोटौ तावत् यत्र बाधः भवति तत्र सत्प्रतिपक्षः नियततया भवितुं नार्हति इत्यादि स्थलविशेषे एवं स्थलविशेषे 30 कोटौ एवम् अनेकान्तिकः सव्यभिचारः इति सूत्रमस्ति तत्र व्यभिचारो नाम अनवस्था अथवा अनवस्थितिः इत्यपि क्वचित् पुस्तकेषु दृश्यते व्यभिचारेण वर्तते इति कृत्वा सः व्यभिचारेण सह सव्यभिचारः इत्युक्तम् अव्यवस्था अव्यवस्थितिः एवम् उभयमपि वर्तते
समानः अर्थः। तर्हि तत्र स्थलं प्रदर्शयति भाष्यकारः शब्दः नित्यः अस्पर्शत्वात् इति प्रयोगः। शब्दे नित्यत्वं साध्यते, हेतुः वर्तते अस्पर्शत्वात्, स्पर्शरहितत्वं तत्र हेतुः। यथा दृष्टान्तस्तावत् आत्मवत् इति दृष्टान्तः। घटादिषु अनित्येषु स्पर्शवत्वं वर्तते इति कृत्वा अतः शब्दे नित्यत्वसाधनाय स्पर्शरहितत्वम् इति हेतुः स्वीकृतः। यत्र यत्र स्पर्शरहितत्वम् आत्मनि तत्र तत्र नित्यत्वम् अस्ति इति कृत्वा तत्र व्याप्तिरस्ति। अनन्तरं अन्वयदृष्टान्तः वर्तते। एवं यत्र यत्र स्पर्शरहितत्वाभावः घटादिषु तत्र तत्र अनित्यत्वमपि अस्ति इति कृत्वा विपरीतमपि व्यतिरेकदृष्टान्तः। एवं यत्र यत्र नित्यत्वाभावः घटादिषु तत्र तत्र स्पर्शरहितत्वाभावः इति कृत्वा व्यतिरेकदृष्टान्तोपि तत्र लभ्यते इति कृत्वा पूर्वपक्षी शब्दः नित्यः स्पर्शरहितत्वात् इति प्रयोगम् अकरोत्। तत्र भाष्यकारः वदति भवद्भिः अन्वयदृष्टान्तः व्यतिरेकदृष्टान्तश्च प्रदर्शितः, परन्तु तद् न युज्यते। यतः यत्र यत्र स्पर्शरहितत्वं तत्र तत्र नित्यत्वम् इति व्याप्तिः नास्ति। यतः स्पर्शरहितत्वं बुद्धौ वर्तते, ज्ञाने वर्तते, तत्र तु नित्यत्वं नास्ति, अनित्यत्वमेव अस्ति इति कृत्वा अन्वयदृष्टान्तस्यापि भङ्गः वर्तते। स्पर्शरहितत्वं स्पर्शे एव अस्ति। एवं व्यतिरेकदृष्टान्तोपि यः प्रदर्शितः तस्यापि क्लेशः वर्तते। यतः परमाण्वन्तर्भावेण तत्र प्रदर्श्यते। यत्र यत्र स्पर्शरहितत्वम् अन्वयदृष्टान्तस्यापि भङ्गः प्रदर्शितः। एवं यत्र यत्र अनित्यत्वं तु परमाणुः नास्ति। यत्र यत्र अनित्यत्वस्य अभावः, नित्यत्वं साध्यं चेत् नित्यत्वस्य अभावः, तत्र तत्र स्पर्शरहितत्वाभावः तत्तु बुद्धान्तर्भावेण तत्र प्रदर्शितम्। एवं यत्र तत्र नित्यत्वं खलु साध्यं। स्पर्शवती परमाणु नित्यत्वभावः गुणे एवं व्यतिरेकव्याप्तेः क्लेशः नास्ति। नास्ति इति कृत्वा वस्तुतः सूत्रमेव अस्ति इति मन्ये। उभयतो व्यभिचरितम् उभयतः अनैकान्तिकम् इति उच्यते। न उभयतः व्यापकत्वादिति स्वयमेव भाष्यकारः वदति। सूत्रमेव अस्ति स्मर्यते। तत्र अनैकान्तिकशब्दस्य व्युत्पत्तिः कथं तत्र वक्तव्या इत्यादिकमपि किञ्चित् सूत्रे उपदर्शितम्। एकश्चासौ अन्तः एकान्तः, एकान्ते भवः एकान्तिकः। भाष्ये एकस्मिन् वर्तते इति, एकस्मिन् अन्ते वर्तते इति कृत्वा ऐकान्तिकः। तस्य विपर्यः न ऐकान्तिकः अनैकान्तिकः इत्यादिना उक्तम्। अत्र एकस्मिन् अन्ते नाम पक्षे इति अभिप्रायेण धर्मिणि धर्मिणि एवं धर्मिणि साध्याभावत्यपि वर्तते किल। एवं वस्तुतः साध्यवत् साध्याभाववत् इति धर्मिद्वयम् इदम् उभयत्रापि वर्तते। साध्याभाववत्येव वर्तते चेत् विरुद्धं भवति। तत् इष्टं किल। तदेव सत्यम्। अत्र तु अन्तशब्दस्य विशेषरूपेण साध्यवान् इति अर्थः मास्तु इति। एकस्मिन् अन्ते वर्तते नाम साध्यवत् भिन्ने च अनैकान्तिकः एवं मास्तु वा। किन्तु हेतुः साध्य सामानाधिकरण्यं वक्तव्यं। साध्यवती एव वर्तते हेतुः।
हेतोः साध्यवत् ऐकान्तिक ऐकान्तिकः ऐकान्तिकः अस्तु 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 समीचीनम् अन्तशब्दस्य एकस्मिन्नेव अन्ते इति अर्थवर्णनं यदा क्रियते सत्यं भो परन्तु अन्तशब्दस्य धर्मी इत्येव अर्थः तद्धर्मी तु साध्यवत् भवति उभयत्रापि अस्ति इत्यर्थः तर्हि धूमवान् वह्निः इत्यादि स्थलेषु यथा वह्निरूपव्यभिचारे हेतुः साध्यवती साध्याभावति च वर्तते इति कृत्वा सः अनैकान्तिकः भवति इति लभ्यते। अनन्तरं विरुद्ध तत्र एकश्च असौ अन्तश्च इति अन्तशब्दस्य कोटिः इत्यपि अत्र अर्थः कुत्रचित् वर्तते। तर्हि एकस्मिन् अन्ते भवः इत्युक्तौ तद्धर्मिसमानाधिकरणः इत्यर्थः लभ्यते। धर्मसमानाधिकरणम् एवं तत् कोटिसमानाधिकरणः इति लभ्यते। तर्हि न एकान्तिकः अनैकान्तिक इत्यनेन ऐकान्तिक इत्यनेन एकधर्मनिश्चयप्रयोजकत्वम् इति लभ्यते। अनेकधर्मनिश्चयप्रयोजकत्वम् अनैकान्तिकस्य लभ्यते इति कृत्वा ज्ञान इति निश्चय इति न सन्देहः एव अनेक धर्म ज्ञान प्रयोजकत्वं यदा हेतोः लब्धं तर्हि अस्य कः अभिप्रायः इत्युक्तौ एकस्मिन्नेव पक्षे साध्यतदभावयोः ज्ञानम् अन्ततो गत्वा तत्र संशयस्य लाभात् तत्र संशयप्रयोजकत्वं हेतोः लभ्यते। अत एव मणिकारस्य लक्षणं साध्यसन्देहजनककोटिपयोपस्थापकपक्षधर्मता ज्ञानजनकत्वे हेत्वभिमतः सः द्वे सति हेत्वभिमतः सः इति तत्र सूत्र अनुसारित्वमपि अस्माभिः ज्ञातुं शक्यते इति। तदनन्तरं विरुद्धः सिद्धान्तम् अभ्युपेत्य तद्विरोधी विरुद्धः इति सूत्रं वर्तते। अर्थस्तु एवं वर्तते अभ्युपेतसिद्धान्तस्य विरोधी यः वर्तते सः विरुद्धः हेतुः। नाम अभ्युपेतसिद्धान्तो नाम कः इत्युक्तौ हेतोः साध्यसाधकत्वम् अस्माकम् इष्टम् अथवा साध्यव्याप्यत्वम् इष्टं परन्तु तस्य विरोधः येन हेतुना प्रतिपाद्यते नाम साध्यव्याप्यत्वस्य अभावः सः विरुद्धः भवति। परन्तु भाष्ये तथा न सिद्धान्तशब्दस्य साध्यपरतयापि व्याख्यानं तत्र वर्तते। क्रियते वृत्तौ भाष्ये कथमस्ति भाष्ये तथा नास्ति। सिद्धान्तम् अभ्युपेत्य तद्विरोधी विरुद्धः नाम अस्त्यात्मेत्येकं दर्शनम् एवं किल अस्ति। तत्र साङ्ख्यमतं किञ्चित् तत्र उक्तमस्ति अस्त्यात्मेत्येकं दर्शनं नास्त्यात्मेति अपरं दर्शनमिति। अत्र ईषत् किञ्चित् साङ्ख्यमतस्य अत्र टङ्कणं वर्तते तत्र किञ्चित् मया यावद् अवगम्यते तत् प्रतिपाद्यते। समीचीनं तत्र साध्यव्याप्यत्वाभावः इति भवता प्रतिपाद्यते। एवं तत्र तु भाष्यरीत्या भाष्ये तावत् कश्चित् सिद्धान्तः स्वीकृतः तस्य सिद्धान्तस्य कश्चन आत्मा अस्ति इति अभ्युपगत्य स्वमतं प्रतिपादयति। प्रतिपादनकाले अस्तित्व अभ्युपगमः यः अस्ति तद्विरोधः भवति चेत् विरुद्धः इत्युच्यते। इदानीं नवीनैः उच्यमानविरोधः तत्र नोक्तः इति भाति। भाष्ये तावत् ततः साध्याभावव्याप्तः हेतु विरुद्धः इति न लभ्यते। भवद्भिरुक्तं तु नवीनमतरीत्या परन्तु वचनविरोधः सिद्धान्तविरोधः कश्चन सिद्धान्तः तत्र साङ्ख्यमते तत्र मूलप्रकृतिः अविकृतिः महदाद्यः प्रकृतिविकृतयः सप्त इति कारिकया तत्र प्रकृतेः तत्र महदादीनां विकारित्वं तत्र ज्ञायते। तत्र कश्चित् अनुमानप्रयोगः साङ्ख्यैः कृतः सोऽयं विकारः व्यक्तेरपैति नित्यत्वप्रतिषेधात् सम्यक् उक्तं नित्यत्वप्रतिषेधात् इत्युक्तम्। अयं यः नित्यत्वप्रतिषेधात् नाम अनित्यत्वम् इत्यर्थः। अनित्यत्वहेतुः स्वसिद्धान्तस्य विरुद्धं वर्तते इति कृत्वा आशयः। कथं स्वसिद्धान्तस्य सोऽयं विकारः व्यक्तेरपैति वा? व्यक्तेरपैति व्यक्तेरपैति
वदामि तत्र अपायः इत्यस्य प्रच्युतिः अपायः इत्यस्य प्रच्युतिः नाम स्वरूप निषेधः इत्यर्थः। तर्हि व्यक्तेरपैति इत्यस्य नश्यति इति वा? नश्यति इति न, व्यक्तेः भिन्नः इत्यर्थः। व्यक्तिं परित्यजति, परिणामवादः खलु तत्र परिणामवादः खलु तत्र एवं कां व्यक्तिं परित्यजति इति। सोऽयं विकारः व्यक्तेः अपैति नित्यत्वप्रतिषेधादिति प्रयोगः। तत्र नित्यत्वप्रतिषेधादिति यः हेतुः वर्तते स्वसिद्धान्तस्य विरुद्धः वर्तते इति उपाधि। व्यक्तेन अभिव्यक्ते इत्यर्थो वा कदाचित्? न व्यक्तेः इत्युक्तौ साङ्ख्यमते स्वयं विकारः व्यक्तेः अपैति नाम स्वयं विकारः व्यक्तेः इति न। व्यक्तिः आत्मलाभः इति भाषते। व्यक्तिः आत्मलाभः, अपायः प्रच्युतिः। प्रच्युतिः नाम स्वरूपप्रतिषेधः निषेधः इति। स्वरूपात् प्रच्युतः। स्वरूपात् प्रच्युतः। व्यक्तेरपैति नाम स्वरूपात् प्रच्युतो भवति। विकारः स्वरूपात् प्रच्युतो भवति। अनित्यत्वात् अनित्यत्वादिति अनुमानप्रयोगः। यत्र यत्र अनित्यत्वं तत्र तत्र परिणामित्वम् अथवा विकारित्वं वर्तते इति कृत्वा तत्र व्याप्तिः वर्तते। परन्तु अनित्यत्वम् इति यः हेतुः प्रयुक्तः सः स्वसिद्धान्तस्य विरुद्धः वर्तते इति। कः अयं सिद्धान्तः इत्युक्तौ उत्तरमेव सत्त्वस्य निषेधे तावत् इदं विरुणद्धि इत्युक्तं। नाम सः तावत् नित्यं स्वीकरोति, नित्यां प्रकृतिं स्वीकरोति। एवं यः सन्पदार्थः तत्र महदादीनां विकारः तावत् तत्र साङ्ख्यैः अभ्युगतः, परन्तु तेषां सत्त्वमिष्टं। यत्र सत्त्वमिष्टं तत्र तु विनाशप्रतिषेधित्वं वर्तते इत्युक्तं। तद् विनाशप्रतिषेधित्वं नाम नाश अप्रतियोगित्वम् इत्यर्थः। तर्हि नित्यत्वम् आगतं, परन्तु यत्र विकारः वर्तते एवं सारः मन्ये तत्र प्रकृतिकारणत्ववादे प्रकृतिर्नित्या, प्रकृतेरपि विकारो वक्तव्यः, प्रकृतेः विकारो वक्तव्यः, प्रकृतेः नित्यत्वमपि वक्तव्यः। विनाशो नास्ति। प्रकृतेः नित्यत्वमपि स्वीक्रियते, प्रकृतेः विकारः अपि स्वीक्रियते। एवं तदेव उच्यते। आत्मलाभः प्रच्युतिः इत्युक्तौ तत्र निषेधः स्वरूपनिषेधः स्वरूपात् प्रच्युतिः तदेव उच्यते। स्वरूपात् प्रच्युतिः इति प्रथमतः उक्तम्। अनन्तरं किम् उच्यते? तत्र सत्त्वादीनां निषेधः क्रियते। तत्र विनाशप्रतिषेधादित्यत्र विनाशप्रतिषेधादि इत्युच्यते। विनाशप्रतिषेधः नित्यत्वसूचकः खलु। विनाशप्रतिषेधः स्वरूपप्रच्युतिः इति उभयमपि उभयम् एकत्र भवितुं नार्हति। स्वरूपात् प्रच्युतिः चेत् विनाशः भवत्येव। विनाशप्रतिषेधः भवति चेत् स्वरूपात् प्रच्युतिः न भवति। एतेन साङ्ख्यमते कुत्र विरोधः इत्युक्ते मूलप्रकृतावेव विरोधः स्यात्। मूलप्रकृतौ विरोधः अन्यत्र नास्ति। भो पुस्तकं स्वीकृत्य मास्तु, तर्हि कदा समाप्यते? व्याख्यानं दृश्येत, अनुव्याख्यानं दृश्येत इति विरुद्धः। अनन्तरं तृतीयः वर्तते प्रकरणसमः। सा नास्ति, इदं सर्वं वार्तिककारेण अपि न योजितं, तात्पर्यटीकायां योजितम् इति वर्तते। वार्तिककारोपि साक्षात् सूत्रस्य अनन्तरं भाष्यस्य अनुकरणं करोति। सर्वस्यापि प्रायः मूलं तात्पर्यटीकैव, अनन्तरम् उदयनाचार्यः तात्पर्यपरिशुद्धः। अनन्तरं प्रकरणसमः। यस्मात् प्रकरणचिन्ता निर्णयार्थम् अपदिष्टः प्रकरणसमः इत्युक्तम्। अयम् अभिप्रायः प्रकरणं नाम पक्षप्रतिपक्षौ तत्र या चिन्ता नाम जिज्ञासा नाम वादप्रकरणे तत्र संशयः जातः। संशयनिवर्तनाय कश्चित् हेतुः प्रयुक्तः, परन्तु सः
साध्य निरूपणाय समर्थः न भवति यतः संशयमेव जनयति। एवं तुल्यबलेन परहेतुना तस्य प्रतिबन्धः भवेत् अतः अयं प्रकरणसमः इत्युक्तः। शब्दः नित्यः शब्दः नित्यः अनित्य धर्म धर्म उपलब्धेः अनित्यधर्म अनुपलब्धेः एवम् अनित्यधर्म शब्दः नित्यः अनित्यधर्म अनुपलब्धेः द्वितीयः प्रयोगस्तावत् शब्दः अनित्यः नित्यधर्म अनुपलब्धेः इति तत्र परस्परं विरोधः वर्तते इति कृत्वा अत्र प्रकरणसमः भवति इत्युक्तं। तर्हि अन्ततो गत्वा संशयस्येव तत्र उदयात् अस्य सव्यभिचारेण सह भेदः कथम् इति प्रश्ने तत्र सव्यभिचारस्थले तत्र हेत्वन्तरं नास्ति एक एव तत्र पर्वतो धूमवान् वन्ये इत्यत्र वन्यात्मक एव हेतुः वन्यवन्यभावयोः संशयम् अत वन्यात्मकः हेतुः धूमधूमाभावयोः संशयं जनयति अथवा संशयजनने समर्थः भवितुम् अर्हति परन्तु सत्प्रतिपक्षस्थले तावत् अयं हेतुः संशयजनने समर्थः न किन्तु अन्यः हेतुः तत्र संशयजनने समर्थः इति कृत्वा तयोः ऐक्यम् अस्माभिः अथवा अभेदः अस्माभिः वक्तुं न शक्यते इति कृत्वा पार्थक्येन तत्र कीर्तनम् इत्युक्तम्। सूत्रार्थः वक्तुं शक्यते वा? यस्मात् प्रकरणचिन्ता स निर्णयार्थम् अपदिष्टः प्रकरणसमः। यस्मात् हेतोः प्रकरणचिन्ता साध्यतदभाव संशयः भवति तद् निर्णयार्थं सः हेतुः निर्णयार्थम् अपदिष्टः प्रयुक्तः अपदिष्टः नाम प्रयुक्तः अपदेशो नाम हेतुः हेतुत्वेन प्रयुक्तः प्रकरणसमः नाम हेतुद्वयमपि निर्णयार्थमेव प्रयुक्तं परन्तु निर्णयं जनयितुं न प्रभवतः। प्रकरणचिन्ता पक्षप्रतिपक्षयोः चिन्ता संशयेव जायते जिज्ञासा विचारः इत्यर्थः तत्र कृतः वर्तते। संशयजनकत्वमेव अन्ततो गत्वा तेषां वर्तते निर्णयजनकत्वं तेषां नास्ति इति कृत्वा तत्र प्रकरणसमः इति दोषः भवति इत्युक्तम्। अनन्तरं साध्यसमः साध्य अविशिष्टः साध्यत्वात् स्वयमपि साधनीयत्वात् साध्यसमः सूत्रे तथा नास्ति अस्तु वा? साध्य अविशिष्टः साध्यत्वात् साध्यसमः इत्येव अस्ति। कः अभिप्रायः इत्युक्तौ साध्य अविशिष्टः भाष्ये तथा अस्ति स्वयमपि हेतुरपि स्वयं साधनीयो वर्तते एवमेवं साध्यत्वात् इत्यत्र साध्यवत् साधनीयत्वात् इति कः अभिप्रायः इत्युक्तौ साध्यत्वेन तुल्यः एवं सोऽपि साध्यः हेतुरपि साधनीयः अस्ति। हरदो वन्यमान् धूमात् इति प्रसिद्धे उदाहरणे तत्र उदाहरणम् अन्यद् आदौ इदमुक्त्वा अनन्तरं भाष्यस्थम् उदाहरणं तत्र वदामि। तत्र हरदो वन्यमान् धूमात् इत्यत्र वह्निरूपहे साध्यसाधनाय धूमरूपहेतुः प्रयुक्तः परन्तु धूमस्य हरदवृत्तित्वमेव एतावत्पर्यन्तं निश्चितं नास्ति इति कृत्वा साध्येन अविशिष्टः नाम साध्यसमशीलः साध्यतुल्यः वर्तते इति कृत्वा अयं साध्यसमः इत्युक्तं। तत्र भाष्यस्थम् उदाहरणं किम् इत्युक्तौ छायायां द्रव्यत्वं साध्यते छाया द्रव्यं गतिमत्वात् इति हेतुः छाया द्रव्यं गतिमत्वात् तर्हि द्रव्यत्वं छायायां साधनीयं हेतुः वर्तते गतिमत्वं परन्तु छायायां गतिमत्वमेव एतावत्पर्यन्तं सिद्धं नास्ति इति कृत्वा गतिमत्वात् गत्याश्रयत्वात् तमः गतिमत्वं न सिद्धमिति न सिद्धम् इति तदपि साधनीयं भवति अतः साध्येन सह अस्य साम्यम् एवं वर्तते साध्यमपि एतावत्पर्यन्तं न निर्णीतं पक्षे यथा तद्वत् अयमपि हेतुः स्वरूपासिद्धिरेव एवं स्वरूपसिद्धिः अभावनिश्चयः अपेक्षते अत्र अभावनिश्चयो एवं संदिग्धा सिद्धिः सिद्धेरेव अत्र असिद्धेः तत्र विभागस्तावत् भाष्येन कृतः वार्तिके तावत् तत्र द्रव्यं छाया इत्यत्र भाष्यं स्मर्यते भाष्यं द्रव्यं छाया तत्र गतिमत्वात् इति प्रयोगे तत्र विकल्पः वर्तते
पुरुषवत् छायायां गतिमत्वं तत्र गृह्यते वा इति चेत् तथा ग्रहीतुं न शक्यते इत्युक्तं तर्हि आवरणकद्रव्यम् इत्यादिना किञ्चित् उपपादितं वर्तते कः अभिप्रायः इत्युक्तौ दीपः एवं वर्तते अनन्तरं तत्र हस्तः एवं स्थापितः हस्तस्य छाया तावत् भित्तौ पतति तर्हि यत्र दीपः वर्तते तस्य क्रियायाम् एव तत्र छायायाः क्रिया अपि वर्तते इति कृत्वा छायायां गतिमत्वं वस्तुतः नास्ति अत्र या क्रिया वर्तते सा क्रिया अत्र वर्तते इति भ्रान्तः पुरुषः अतः छायायां गतिमत्वं वस्तुतः नास्ति इत्यादि नीलं तमश्चलति एवमेवं दीपापसरणक्रिया छाया इत्यस्य तमः इत्येव उक्तम् आचार्य परन्तु वार्तिके तावत् किम् उक्तम् इत्युक्तौ केवलं तत्र प्रकाशस्रोतसि एव क्रियामात्रं न किन्तु यत् आवरणपदार्थः वर्तते खलु तत्र क्रिया अस्ति चेदपि अत्र भ्रमः उपपादयितुं शक्यते उभयविधम् उक्तं भाष्ये तावत् केवलं यत्र स्रोतः वर्तते प्रकाशस्रोतः तत्र क्रिया अस्ति चेदेव अत्र छायायां क्रिया प्रतिभाति इत्युक्तं परन्तु इदं स्थिरं भवति आवरणे तत्र क्रिया भवति चेदपि तत्र छायायां क्रिया तत्र प्रतिभाति टीकायां बहवः नूतनप्रमेयाः सन्ति इति वयं वदामः किल वार्तिके अत्यन्तम् अपूर्वपदार्थाः बहवः सन्ति अतः तत्र गतिपत्वम् इति यद् वर्तते तद् वस्तुतः प्राप्तिप्रतिषेधः इत्यादिना तत्र स्थापितं वर्तते अन्ततो गत्वा छायायां गतिपत्वम् इति उक्तं तत् भवितुं नार्हति तत्र गत्याश्रयित्वम् इति यद् वर्तते सः भ्रान्तिविषये एव वस्तुतः तत्र गत्याश्रयित्वं छायायाः नास्ति इत्यादिना तत्र स्थापितम् अनन्तरं कालातीतः इति अन्तिमः हेत्वाभासः कालात्ययापदिष्टः कालातीतः इति सूत्रं कालस्य अत्ययेन अपदिष्टः हेतुः कालातीतः कालस्य अत्ययेन नाम अतिक्रमणेन अपदिष्टः यः हेतुः अप्रयुक्तः यः हेतुः सः कालातीतः इत्युक्तम् अत्र अस्माकं नाम नवीनग्रन्थेषु प्रमाणान्तरेण निश्चितः सः बाधितः इति क्रमः न दृश्यते कालस्य अतिक्रमणमेव अत्र मुख्यतः तत्र विचारितं वर्तते तत्र उदाहरणं समीचीनम् उदाहरणं दत्तमस्ति शब्दः नित्यः संयोगव्यङ्ग्यत्वात् इति तत्र हेतुः रूपवति इति दृष्टान्तः यथा घट प्रदीपसंयोगेन तद्गतरूपं शब्दः नित्यः संयोगव्यङ्ग्यत्वात् रूपवत् कथं रूपं तु नित्यं नास्ति किल रूपवत् इत्येव अस्ति दृष्टान्तः रूपम् इत्येव दृष्टं शब्दः नित्यः संयोगव्यङ्ग्यत्वात् रूपं नित्यं वा जगतीतलवर्ति रूपं एकमेव इति पक्षे नित्यमेव भवति तद्भवति एकमेव इति पक्षे नित्यमेव रूपवती इत्येव अस्ति आकृत्यधिकरणेन प्रयोगवेदाधिकरणे कौस्तुभे अस्ति नीलं एकमेव नीलम् आकृत्यधिकरणेपि अस्ति किल गुणे वा इति अस्ति प्रयोगवेदाधिकरणे तु कौस्तुभे तु स्पष्टमस्ति अरुणाधिकरणे वर्तते आरुण्यम् अरुणाधिकरणेपि वर्तते एकं यदि नित्यमिति पक्षे रूपस्य नित्यत्वपक्षे तत्र जगतीतले एकमेव नीलरूपम् अस्ति इति एकः पक्षः तत्रैव वस्तुशक्तिः खण्डदेवाचार्यमते तथा नास्ति ते तु अत्र रूपवती इत्यस्ति वा तत्र दीप तं प्रति प्रयोगः स्यात् तर्हि यः एवं रूपस्य नित्यत्वं मन्यते तथा नास्ति वा प्राभाकरः रूपं नित्यं न मन्यते तत्र तु नैयायिकं प्रति रूपवती इति कथं वक्तुं शक्नोति मीमांसको वा मीमांसकः तथा मन्येत नैयायिकं प्रति कथं परन्तु तदुपरि ग्रन्थस्तु तत्र भेरीदण्डसंयोगः अत्र संयोगस्य कारणत्वम् अस्य कार्यत्वम् इत्यादिकं तत्र उपपादनकाले रूपस्य रूपत्ववती स्यात् संयोगेन रूपं युज्यते तथा चेत् सन्निकर्षः ಇಲ್ಲ
प्रदीपेन रूपमिव रूपत्वमपि एवमेव रूपत्ववती रूपत्वं सर्वेषां युज्यते एवं सन्निकर्षोऽपि अभिव्यञ्जकः व्यक्त्यवच्छेदेन सन्निकर्षः अभिव्यञ्जकः आलोकः तर्हि प्रदीप घटसंयोगः यदा वर्तते तदा तद्गतं रूपम् अभिव्यज्यते कालात्यपदिष्टव्याख्यानं श्रूयतां समीचीनं भवति तद्वत् भेरीदण्डसंयोगः यदा वर्तते तत्काले शब्दः न उत्पन्नः यः शब्दः नित्यः वर्तते तस्य अभिव्यक्तिः जाता इति तेषाम् आशयः परन्तु तस्य खण्डनमेवं कृतं रूपस्थले पूर्वमपि वर्तते परमपि वर्तते यदा तावत् संयोगः वर्तते तत्काले रूपस्य अभिव्यक्तिरस्ति यदा तावत् संयोगः नष्टः तत्काले रूपाभिव्यक्तिर्नास्ति इत्युक्तं परन्तु शब्दस्थले क्लेशः वर्तते यतः दूरे कश्चित् पुरुषः स्थितः भेरीदण्डसंयोगेन शब्दः जनितः संयोगः अस्ति चेदेव तत्र अभिव्यक्तिः संयोगाभावे अभिव्यक्त्यभावः इत्यादिकं नास्ति यतः यदा तावत् दण्डसंयोगः वर्तते तत्काले एव पुरुषः शब्दं गृह्णाति इति न किञ्चित् तत्र कालव्यवधानेन तत्र शब्दं तत्र गृह्णाति कालव्यवधानेन एव गृह्णाति अत एव दूरेण स्थितः पुरुषः इति कथितं समीपस्थे तावत् क्लेशः नास्ति समीपस्थेपि तत्र भवति संयोगः प्रथमतः एवम् अनन्तरं विभागकाले कदाचित् शब्दस्य अभिव्यक्तिः भवति अतः अभिव्यञ्जककालम् अत्येति एवं अभिव्यङ्ग्यः रूपादिः न अभिव्यञ्जकदीपादिसंयोगकालं न अतिक्राम्यते एवं अत्येति अत्र तु अत्येति अत्येति इति कृत्वा अयं कालात्ययापदिष्टः इत्युक्तं तत्र श्लोकोऽपि यस्य येनार्थसम्बन्धः तत्रैव अस्ति अस्ति एवं यस्य येनार्थसम्बन्धः दूरस्थेनापि तस्य सह अर्थतो ह्यसमर्थानाम् आनन्तर्यम् अकारणम् इति श्लोकः अपि परन्तु इदानीं कालात्ययापदिष्टः इति परन्तु नवीनग्रन्थेषु कथम् अस्ति अस्मिन्नेव स्थले उपयुज्यते नहीं नवीनग्रन्थेषु उत्पत्तिक्षणावच्छिन्नो घटः एवं खलु लिखितमस्ति तत्र असङ्कीर्णपादस्थलम् इत्यादिकं कालात्ययः तत्रैव भवति कालात्ययः नाम कालभेदः कालभेदेन पदार्थबाधो वक्तव्यः पक्षे साध्याभावः तत्रैव वक्तव्यो वा एवं कुत्र उत्पत्तिक्षणः नावच्छिन्नगन्धः घटः गन्धवान् पृथ्वीत्वात् अवश्यं कालस्तु अस्ति किल तत्र तत्रापि मुक्तावल्यां लिखितं तद् नहीं तथा नास्ति कालात्ययापदिष्टशब्दस्य अर्थः उत्पत्तिक्षणावच्छिन्नो घटः गन्धप्रागभावावच्छिन्नो घटः गन्धवान् इति स्थलमेव तत् उपलक्षिततया हृदो वन्यमान् इत्यादिकं यथाश्रुतं न योज्यते न युक्तमस्ति अत्र तदेव अस्तु इति एतावदुक्त्वा अमुम् अवकाशं दत्तवद्भ्यः सर्वेभ्योऽपि मम कार्तज्ञं विनिवेद्य विरमामि।